गीता ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः। दत्तात्रेयसमारम्भां नृसिंहादिकमध्यमां सच्चिदानन्दपर्यन्तां वन्दे गुरुपरम्पराम्। अथ ध्यानम् हंसाभ्यां परिवृत्तहार्दकमले शुद्धे जगत्कारणं विश्वाकारमनेकदेहनिलयं स्वच्छन्दमानन्दकं सर्वाधारमखण्डचिद्घनरसं पूर्णं ह्यनन्तं शुभं प्रत्यक्षाक्षरविग्रहं गुरुवरं ध्यायेद्विभुं शाश्वतम्। नमामि सद्गुरुं शान्तं प्रत्यक्षं शिवरूपिणं शिरसा योगपीठस्थं मुक्तिकाम्यार्थसिद्धये। प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभयकरं शान्तं स्मरेद्तं नामपूर्वकं प्रसन्नवदनाम्भोजं सर्वदेवस्वरूपिणं तत्पादोदकजां धारां निपतन्तीं च मूर्धनि तया संक्षालयेद्बाह्यम् आन्तरं दैहिकं मलं तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः। तीर्थानि दक्षिणे पादे वेदास्तन्मुखमाश्रिताः पीयूषभाजनं हंहो सद्गुरो करनेत्रयोः आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। ऋषय ऊचुः गुह्याद्गुह्यतरा सारा गुरुगीता विशेषतः तव प्रसादात् श्रोत्यत्वा तां सर्वा ब्रूहि सूतनः। सूत उवाच कैलासशिखरे रम्ये भक्तानुग्रहतत्परं प्रणम्य पार्वती भक्त्या शङ्करं परिपृच्छति। पार्वत्युवाच नमस्ते देवदेवेश परात्परजगद्गुरो सदाशिवमहादेव गुरुदीक्षां प्रयच्छ मे। भगवन् सर्वधर्मज्ञा व्रतानामुत्तमोत्तमं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमद्भुतं। केन मार्गेण भो स्वामिन् देहि ब्रह्ममयो भवेत् कुरु मेऽनुग्रहं देव नमामि चरणौ तव। ईश्वर उवाच मम रूपासि देवि त्वं त्वद्भक्त्या त्वददाम्यहं लोकोपकारकः प्रश्नः कृतः केन
केनापि नो पुरा यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुः स्मृतः विकल्पं यस्तु कुर्वीत स भवेत् पातकी गुरौ दुर्लभं त्रिषु लोकेषु तच्छृणु प्रवदाम्यहं गुरुं ब्रह्मा ज्ञानान्यत् सत्यं सत्यं वरानने वेदशास्त्रपुराणानि सेतिहासादिकानि च मन्त्रतन्त्रादिविद्याश्च स्मृतिरुच्चाटनादिकम् शैवशाक्तागमादीनि ह्यन्ये च बहवो मताः भ्रामकाः सर्व एवैते जीवानामल्पचेतसां यज्ञो व्रतं तपोदानं जपस्तीर्थं तथैव च सर्वेषामेव जन्तूनां सर्वे मार्गा प्रतारकाः जपस्तपो व्रतं तीर्थं यज्ञो दानं तथैव च गुरुतत्त्वमविज्ञाय सर्वं व्यर्थं भवेत् प्रिये गुरोर्विद्यात्मनो नान्यत् सत्यं सत्यं न संशयः तल्लाभार्थं प्रयत्नस्तो कर्तव्यो हि मनीषिभिः रूढा विद्या जगन्माया देहेऽस्तिध्वान्तरूपिणी तद्वारकः प्रकाशश्च गुरुशब्देन कथ्यते यदङ्घ्रे कमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं भवसिन्धोश्च तं गुरुं प्रणमाम्यहम् देहि ब्रह्ममवेद्यस्मात् तदिदानीं प्रकाशये सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात् गुरोः पादोदकं पीत्वा धृत्वा शिरसि पावनं सर्वतीर्थवगहस्य सम्प्राप्नोति फलं नरः शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः गुरोः पादोदकं देवी संसारार्णवतारकम् अविद्यामूलनाशाय जन्मकर्मनिवृत्तये ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत् गुरुपादोदकं पानं गुरोरुच्छिष्टभोजनं गुरुमूर्ते सदा ध्यानं गुरुस्तोत्रं परो जपः स्वदेशिकस्यैष नामकीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशिकस्यैव च रूपचिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं यत्पादपांसवः सन्तः केऽपि संसारवारिधे सेतुबन्धाय कल्पन्ते देशिकं तमुपास्महे काशीक्षेत्रं निवासश्च जाह्नवीचरणोदकं गुरुर्विश्वेश्वरः साक्षात्
तारकं ब्रह्म निश्चितं गुरोः पादाङ्कितं यत्र गया साधोक्षजोद्भवा तीर्थराजः प्रयागोऽसौ गुरुमूर्त्यै नमो नमः गुरुमूर्तिं स्मरेन्नित्यं गुरोर्नाम सदा जपेत् गुरोराज्ञां प्रकुर्वीत गुरोरन्यं न भावयेत् गुरुवक्त्रे स्थिता विद्या प्राप्यते तत्प्रसादतः तस्मात् तं देशिकं ध्यायेत् यथा यशोचित्प्रियं स्वकं स्वाश्रमं च स्वदाचिं च स्वकीर्तिं पुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरुमेव समाश्रयेत् अनन्याश्चिन्तयन्तो ये ध्रुवं तेषां परं पदम् तस्मात् सर्वप्रयत्नेन गुरोराराधनं कुरु गुरोर्मुखाश्च सम्प्राप्य देवी ब्रह्मात्मसंविदं त्रैलोक्यस्फुटवक्तारो देवर्षि पितृमानवाः गुकारश्चान्धकारो हि ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्मा गुरुरेव न संशयः गुकारश्चान्धकारस्तु ऋकारस्तन्निरोधकः अन्धकारविनाशित्वा गुरुरित्यभिधीयते गुकारस्याद्गुणातीतो रूपातीतो ऋकारकः गुणरूपविहीनत्वात् गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो मायादिगुणभासकः ऋकारोऽस्ति परं ब्रह्मा मायाभ्रान्तिविमोचकम् एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभम् हाहाहूः गणैश्चैव गन्धर्वैरपि पूजितं ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरोः परं गुरोराराधनं कार्यं स्वजीवत्वं निवेदयेत् आसनं शयनं वस्त्रं वाहनं भूषणादिकं साधकेन प्रदातव्यं गुरोः सन्तोषकारणम् कर्मणा मनसा वाचा नित्यमाराधयेद्गुरुं दीर्घदण्डं नमस्कुर्यात् निर्लज्जो गुरुसन्निधौ शरीरमर्थं प्राणांश्च सद्गुरुभ्यो निवेदयेत् आत्मानपि स्याय वैदेहो जनको यथा गुरुरेव जगत्सर्वं ब्रह्म विष्णु शिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं यस्यानुग्रहमात्रेण हृदये जायते क्षणात् ज्ञानं च परमानन्दः सद्गुरुः शिव एव सः
भस्मकीटविडन्तं हि देहं स्थूलं वरानने त्वं मूत्ररुधिरान्त्रास्थि मलं मांसादिभाजनं संसारवृक्षमारूढा पतन्तो नरकार्णवे सर्वे येनोद्धृता लोकास्तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्मा तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। देहे जीवत्वमापन्नं चैतन्यं निष्कलं परं त्वं पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अखण्डं परमार्थं सत् ऐक्यं च त्वन्ततो शुभम् असिना दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्ना नीराजितपदाम्बुजं वेदान्ताम्बुजसूर्याभं श्रीगुरुं शरणं व्रजेत्। चैतन्यं शाश्वतं शान्तं मायातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं चेति यत्किञ्चिज्जगतीतले व्याप्तं यस्य चिता सर्वं तस्मै श्रीगुरवे नमः। त्वं पिता त्वं च मे माता त्वं बन्धुस्त्वं च दैवतं संसारप्रीतिभङ्गाय तुभ्यं श्रीगुरवे